प्रियाः श्रोतारः, आकाशवाण्याः संस्कृतसाप्ताहिकीति श्रव्य संस्कृत पत्रिकायाः अस्मिन् नूतने अंके भवतां सर्वेषां हार्दिकं स्वागतम् अभिनन्दनं च। सहृदयानां मनोविनोदकरं नूतनम् अंकम् आदाय पुनरेकदा उपस्थितः अस्मि अहं पुनीत त्रिपाठी। प्रियाः श्रोतारः, सुभाषितमिति प्रकल्पे अद्य साक्षात्काराय समागतः अतिथिः श्रीयुतः यतीन्द्र कुमार शर्मा वर्यः प्रदूषणविषये रचितं नैजं सुभाषितमेव प्रस्तौति, श्रूयतां तावत्। मनो न रमते किंचिन्मात्रं चलरे नगर निवासिन् ग्रामं नास्ति विशुद्धं जलमपि पातुम् पवनो शक्तः प्राणान् दातुम् शुद्धं जलवायो ग्रहणार्थं चलरे नगर निवासिन् ग्रामं मनो न रमते किंचिन्मात्रं चलरे नगर निवासिन् ग्रामम्। धन्यवादः श्री यतीन्द्र कुमार शर्मा वर्याय। श्रोतारः, कस्यचिदपि कार्यक्रमस्य उत वा विवरणस्य प्रसङ्गः अपेक्षते, येन कारणेन विषयः सुस्पष्टो भवति। एतदर्थम् एतस्मिन् कार्यक्रमे प्रसङ्गं गायति सुमधुरस्वरेण वाद्ययन्त्रेण च अस्माकं सहयोगी नरेन्द्र दत्त सेमवालः। ध्येयं वदन्ति शिवमे वहि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तु तैरपि विभासि यतस्त्वमेव तस्मात् त्वमेव शरणं मम दीनबन्धो। भवते कर्णप्रियाय प्रसङ्गाय साधुवादाः। प्रियाः बान्धवाः, अधुना देशैः विदेशैश्च सम्बन्धाः वार्ताः शृण्वन्तु। सारांशरूपेण याः कथयति अस्माकं सहयोगिनी सुषमा शर्मा। प्रधानमन्त्रिणा नरेन्द्र मोदिना इस्राएल हमास देशयोर्मध्ये गजा स्थले प्रतिबन्धितानां विमुक्तये सज्जीभूतस्य प्रस्तावस्य स्वागतं विहितम्। उत्तरकाश्यां विध्वस्त सुरंग मध्ये पिहित कर्मकराणां निष्कासनाय साहाय्योद्धाराभियानं चरमोत्कर्षे प्रचलति। राजस्थान विधानसभीय निर्वाचनानां कृते प्रचाराभियानं समाप्तिं प्रति यातम्। मतदानं शनिवासरे भविता। प्रधानमन्त्री नरेन्द्र मोदी उत्तरप्रदेशे मथुरायां सन्त मीराबाई जन्मोत्सवे भागं गृहीतवान्। 20-20 अन्ताराष्ट्रिय क्रिकेट प्रतिस्पर्धायाः श्रृंखलायां प्रथमो द्वन्द्वः भारत ऑस्ट्रेलिया मध्ये भविता। विदेशमन्त्रिणा एस जयशंकरेणोक्तं यत् G20 डिजिटल शिखर सम्मेलने बहवः नेतारः इस्राएल हमास संघर्षे सम्भाषणं विहितम्। नवदिल्ल्याम् आयुर्वेद ज्ञान निपुण्य पदक्षेपः प्रारब्धः, अग्नि अभियानम् अपि प्रारब्धम्। धन्यवादः सुषमायै। मे बान्धवाः, आयान्तु सम्प्रति शृण्वन्तु ज्ञानविज्ञान उपभागः। साक्षात्कारे प्रसङ्गेऽस्मिन् अतिथि विद्वान् श्रीयुत यतीन्द्र कुमार, प्रसिद्ध संस्कृत कविः, सेवानिवृत्तः संस्कृत प्राचार्यः दिल्ली सर्वकारे। तैः समं संवादं करोति अस्माकं सहयोगी डॉक्टर युवराज भट्टराई। नमो नमः। प्रिय श्रोतारः, अद्यतने साक्षात्कारे अस्माभिः सह अतिथिरूपेण उपस्थितो वर्तते संस्कृत समाराधन तल्लिनः संस्कृत विद्वान्, संस्कृत स्वयंसेवी, संस्कृत कविः श्री यतीन्द्र कुमार शर्मा वर्यः, यो हि दिल्ली शिक्षा निदेशालयस्य अन्तर्गतं सर्वोदय विद्यालयस्य सेवानिवृत्तः प्राचार्यः अस्ति। असौ श्रेष्ठ राज्य शिक्षक पुरस्कारेण समं
भूरि पुरस्कारैः सभाजितः अस्ति। अपि चासौ संस्कृतस्य विख्यातः आधुनिकः कवि, नाट्यकारः, गीतानुवादकः चापि वर्तते। आचार्यवर एतस्मिन् विशिष्टे संस्कृत साप्ताहिकी कार्यक्रमे तत्र भवते आकाशवाणी पक्षतः अकैतवं हार्दं स्वागतं व्याहरामि। नितान्तम् एव प्रसीदामि स्वस्ति भवते युव विदुषे। मान्यवर, एवं तु भवान् अध्यापकः, परं भवान् सुकविरपि अस्ति। अहं ज्ञातुमिच्छामि यत् संस्कृतकाव्यलेखनं भवता कदा प्रभृति कस्यां परिस्थितौ च प्रारब्धम् इति। सुष्ठुः प्रश्नः कृतः भवता। अहं छात्रकालादेव स्वमातुल महोदयेन सह तदा काले हिन्दी कविसम्मेलने गच्छामि स्म। एवं तदैव मम मनसि मम मातुल महाभागानां च प्रेरणया श्री रमेशचन्द्र शास्त्री वर्याणां एवं प्रेरणया मम गुरवश्च ते एव काव्यरचना प्रेरणाः समुत्पन्नाः सञ्जाताः। एवं लघु छन्दसि मया अनुष्टुप् छन्दसि श्लोकानां रचना कृता। एवं यदाहं दिल्ली सर्वकारस्य विद्यालये अध्यापकः जातः तदा 81-नवदशशततमे वर्षे पर्यावरणस्य समस्या आसीत्। एवं तदा रक्तबसयानानि डीजल सहायतया प्रचलन्ति स्म। एवं तदा अस्मिन् विषये सर्वप्रथमं गीतं रचितम्। अहो मनो न रमते किञ्चिन्मात्रम् चल रे नगर निवासिन् ग्रामम्। वाह, अतिशोभनम्। एकम् अपरमपि श्रावयन्तु। नास्ति विशुद्धम् जलमपि पातुम् पवनो शक्तः प्राणान् दातुम्। अहो शुद्धम् जलवायुम् ग्रहणार्थम् चल रे नगर निवासिन् ग्रामम्। अहो शोभनम्। तत्र पर्यावरणं प्रति या भवतां जागरूकता अस्ति सा अतीव शोभना। सम्प्रति मान्य महोदय, अहं प्रष्टुमिच्छामि यत् भवतः काव्यलेखनयात्रा तदा प्रभृति तु सुष्ठु प्रचलिता, परं सम्प्रति कथं चलति, अथ च किमस्ति भवतः काव्यानां वैशिष्ट्यं, कृपया श्रोतृजनेभ्यः प्रतिपाद्यताम्। सेवानिवृत्त्यनन्तरं मम काव्यरचना यात्रा सुचारुरूपेण प्रचलिता अस्ति। एवं यतोहि पूर्वं तु सेवाकाले समयः नासीत्। सत्यम्। अधुना तु समयः एव वर्तते। अस्तु। तो सुष्ठु प्रकारेण काव्यरचना यात्रा प्रचलति। अधुनातने कानि कानि काव्यानि पद्यानि वा भवद्भिः विरच्यन्ते, यथा सामाजिकजागरूकतायै स्युः, छात्राणां शिक्षणाय वा स्युः, बालानां बोधाय वा स्युः, तद्विषये किञ्चित्। कक्षासु मया बालानां समक्षम् एवं श्लोकमाध्यमेन गायनमाध्यमेन अहो पाठितः। तदा बालानां मनसि अतीव शीघ्रं प्रभावः सञ्जातः। सत्यं। गेयता तेषां तत्र गेयता प्रमुखा आसीत्। एवम् एवम्। अन्यत् मम कार्यशैली प्रतियोगिता माध्यमेन छात्राणां मनसि एतादृशी भावना समुत्पन्ना कृता यत् ते अग्रे गत्वा स्वलक्ष्ये प्राप्तुं शक्याः भवन्ति। एवम् एवं। प्रतिस्पर्धाया युगे प्रतिस्पर्धत्वं तेषु जागृतं भवेत् इति। अस्तु मान्य महोदय, यद्यपि भवान् सुकविः, परं भवता संस्कृतनाट्यानि अपि विरच्यन्ते। भवद्विरचितं राष्ट्रभक्तिपरकं कारगिल विजयम् इति नाट्यं तु सुप्रसिद्धम्। तन्नाट्यं दिल्ली संस्कृत अकादमीतः पुरस्कृतमस्ति। कृपया तन्नाट्यरचना विषये प्रोच्यताम्, तस्य भावभूमि विषये उच्यताम्। मया कारगिल विजय नाटकः संरचितः। यदा कारगिल युद्धः सञ्जातः तदा अनेकानां सैनिकानां बलिदानं जातं। सत्यं। तद्दृष्ट्वा मम मनसि एतादृशं नाटकं लेखितुं प्रेरितः। एवं तद् नाटकं दिल्ली संस्कृत अकादम्या पुरस्कृतम्। एवं तत् नाटके या कथा आसीत् तत् एकस्य सैनिकस्य आसीत्। एवं यदा सैनिकः सीमाक्षेत्रे आसीत् तदा तस्य विवाहस्य अपि तिथिः समागता आसीत्। एवम् एवं। यदा गृहे आसीत् तदा विवाहः सञ्जातः तस्य। विवाहानन्तरं दिनद्वय पश्चात् तस्य
एका सूचना आयाता यत् सीमायाम् आगतः शीघ्रमेव अच्छा आगच्छन्तु, तदा सः गतः बलिदानं प्राप्तः। तत् कथां नीत्वा मया एषः नाटकः विरचितः। आचार्यवर नवीन अहं पृच्छामि यत् संस्कृतसाहित्यं वैश्विकसाहित्यात् कथं विशिष्यते उत वा कथं विद्यते, कृपया उच्यताम्। प्रिय अनुज, संस्कृत साहित्यं तु विशिष्यते एव। तत्र सर्वविधं ज्ञान साहित्यं लभते। संस्कृत साहित्ये धार्मिक असहिष्णुता न वर्तते, कस्यापि धर्मस्य विरोधः न कृतः। एवं अतः वैश्विक साहित्यात् विशिष्टः वर्तते। सत्यम्। अस्तु आचार्यवर, नवीन रचनाकारैः उदीयमानैः कविभिश्च साकं भवतः सम्पर्कः निरन्तरं कविगोष्ठीषु अन्यासु सभासु वा जायते। अतः नवीन कवीनां लेखकानां च संस्कृतं प्रति कीदृशः दृष्टिकोणः, तेषां मेलने च भवतः कीदृशोऽनुभवः, कृपया प्रोच्यताम्। मया अनेकवारं कविसम्मेलनेषु तेषां सान्निध्यं प्राप्तम्। अधिकतरः कवयः ते भक्तिपरकम् एव रचनां श्रावयन्ति। एवं मम कथनमस्ति यत् ते सार्वजनिक सामाजिक विषयं नीत्वा एव कविता रचनां कुर्वन्तु। सरल भाषायाम् एव रचना भविता तो अधिकतरं सुन्दरं भविष्यति। एतत् अतिरिक्त विषयानपि नीत्वा रचनां कुर्वन्तु। एवं तत्र भक्तिकाव्येषु अस्माकं रतिः आधिक्येन अस्ति इति यूनामपि, यतोहि भक्तेः अध्यात्मस्य च प्रभावः अतीव वर्तते इति कृत्वा मन्ये। तत्र भावाकुलता यादृशी भक्तिकाव्ये अस्ति तादृशी भावाकुलता अन्येषु न दृश्यते। परं ये श्रोतारः सन्ति तान् दृष्ट्वा एव रचना कर्तव्या। एवं सम्प्रति ते भक्तिम् अतिरिच्य अन्यत् किमपि इच्छन्ति, शृङ्गारादिकम् इत्यादिकं। परं शृङ्गारस्य अपि प्राचुर्यं तु अस्ति एव अस्माकं काव्येषु वर्तते। परं आधुनिक कवयः शृङ्गाररसं नीत्वा न श्रावयन्ति कविताम्। अस्तु आचार्यः, भवान् तु संस्कृतस्य सुख्यातः कवि अस्ति। सभासु श्रोतृवृन्दः भवतः काव्यरसं पायं पायम् आनन्दसागरे निमज्जति। तर्हि सम्प्रति अवसानसमये एकां कवितां एकपद्यात्मिकामेव श्रावयन्तु कृपया। महोदय, अहं नवीनां रचनां श्रावयामि। एका रचना मया विरचिता। सनातनेन भूषितं सुधर्म कर्मणे रतं नवीनमेव सादरं सदा नमामि भारतं। सनातनेन भूषितं सुधर्म कर्मणे रतं नवीनमेव सादरं सदा नमामि भारतं। सदा जगद्विभूषितं विकास मार्ग धावितं सुशांत चित्त गृहमिदं सदा नमामि भारतं। वाह! सदा जगद् विभूषितं विकास मार्ग धावितं सुशांत चित्त गृहमिदं सदा नमामि भारतं। सदा नमामि भारतम्। अतिशोभनम् मान्य महोदय, भवता साक्षात्काराय नैजः समयः कल्पितः। एतदर्थं भवते धन्यता वचांसि समर्पयामि। भवतामपि धन्यवादः। एतत् सौभाग्यं मया प्राप्तं यत् भवतां स्वागतम्। धन्यवादः। साक्षात्काराय धन्यवादः श्री यतीन्द्र शर्मवर्याय। प्रियाः श्रोतारः, संस्कृत जगति नानाविधाः कार्यक्रमाः, कार्यशालाः, संगोष्ठयश्च दृगोच्चरी भवन्ति। दिग्दर्शन प्रभागे कानि कानि कार्याणि विधीयमानानि इति प्रतिपादयति मम सहयोगी पुरुषोत्तम शर्मा। केन्द्रीय संस्कृत विश्वविद्यालयेन द्वितीयः क्षेत्रीय युव महोत्सवः मंगल बुधवासरयोः आयोजयिष्यते। विश्वविद्यालयस्य अगरतला स्थिते एकलव्य परिसरे महोत्सवस्य आयोजनं भविष्यति। श्री लाल बहादुर शास्त्री केन्द्रीय संस्कृत विश्वविद्यालयस्य प्रथमः दीक्षान्त महोत्सवः दिसम्बर मासस्य 5मे दिने भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मू वर्या दीक्षान्त महोत्सवस्य मुख्यातिथित्वं निर्वाहयिष्यति।
केन्द्रीय संस्कृत विश्वविद्यालयस्य श्री सदाशिव परिसरे त्रिदिवसीया अन्ताराष्ट्रिया संगोष्ठी आयोज्यते। एषा संगोष्ठी सोमवासरे पूर्णा भविष्यति। धन्यवादः भवते। मे मित्राणि, आयान्तु बालेभ्यः विनिर्मिता सुसज्जिता च बालवल्लरी इति अनुभागं शृण्वन्तु। प्रभागोऽयं कथयति अस्माकं सहयोगिनी साधना शर्मा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति काकस्य उपायः। एकः महावृक्षः आसीत्। तत्र एकः काकः पत्न्या सह वसति स्म। तस्यैव वृक्षस्य कोटरे कश्चन कृष्णः सर्पः अपि वसति स्म। यदा काकी प्रसूता भवति तदा कृष्णः सर्पः तस्याः शावकान् खादति स्म। एतेन काकः काकी च महत् दुःखम् अनुभवतः स्म। अतः एकदा काकः स्वमित्रस्य शृगालस्य समीपं गत्वा स्वदुःखं व्यक्तवान्। तदा सः एकम् उपायं सूचितवान्। तदनन्तरं काकः उड्डयनं कुर्वन् नगरम् आगतवान्। तत्र महाराजस्य प्रसादस्य सरोवरे अन्तःपुरस्त्रियः जलक्रीडायां मग्नाः आसन्। तासां वस्त्राणि आभरणानि च सरोवरस्य सोपानेषु स्थापितानि आसन्। काकः तत्र गतवान् एकं सुवर्णहारं स्वीकृत्य अरण्याभिमुखं प्रस्थितवान्। तद्दृष्ट्वा राजभटाः काकम् अनुसृतवन्तः। काकः अरण्यम् आगत्य महावृक्षस्य कोटरे तं हारं पातितवान्। स्वयं च दूरं गतवान्। राजभटाः अत्र आगतवन्तः। कोटरे तत्र हारं दृष्टवन्तः। तदा तत्र स्थितः कृष्णसर्पः कोपेन बहिः आगतवान्। राजभटाः दण्डप्रहारेण तं मारितवन्तः। हारं च नीतवन्तः। तदनन्तरं काकः पत्न्या सह सुखेन जीवितवान्। अत एव बालाः, कर्म फलदमेव भवति। अशुभस्य अशुभं फलं, शुभस्य च शुभं फलम्। प्रिय बान्धवाः, भारतं स्वीय पारस्परिक प्रेम्णे स्नेहाय एकतायै च ज्ञायते। नाना धर्म जाति भाषा भाषिते अस्मिन् राष्ट्रे एकतां स्वीय स्थानं भजते। एताम् एकतां विभिन्न भाषासु कथ्यते अस्माकं सहयोगिन्या मुदिता वेतालेन। प्रथमं वाक्यमस्ति भारतं जगतः दीर्घतमं गणतंत्रमस्ति। पहला वाक्य है भारत विश्व का विशालतम गणतंत्र है। मराठी में भारत विश्वात सर्वात मोठे प्रजासत्ताक राज्य आहे। द्वितीयं वाक्यमस्ति भारतीय गणतंत्रस्य मूलं संविधानं वर्तते। दूसरा वाक्य है भारतीय गणतंत्र का मूल संविधान है। मराठी में भारतीय प्रजातंत्राचे मुळात संविधान आहे। तृतीयं वाक्यमस्ति भारतीय संविधानस्य रचना 1949 वर्षे नवंबर मासस्य 26 दिनांके अभवत्। तीसरा वाक्य है भारतीय संविधान की रचना 26 नवंबर 1949 में हुई। मराठी में भारतीय संविधानाची रचना 26 नोव्हेंबर 1949 ला झाली। धन्यवादाः। प्रियाः श्रोतारः, भवतां समेषां प्रतिपुष्टि प्रक्रिया अस्मभ्यं सर्वदा प्रेरणादायका भवति। एतदर्थं भवन्तः कार्यक्रमसम्बन्धाः स्वीय प्रतिक्रियाः अस्माकं ईमेल संकेते प्रेषयन्तु। ईमेल संकेतो वर्तते samskritasaptahiki@gmail.com इति। साम्प्रतं भित्तौ स्थापिता घटिका सूचयति